काश्यपावत्सारणे ध्रुवत्रयार्णये प्रवरान्विताश्रमणेः नत्रे त्रयार्णये प्रवरान्विताम् काश्यवर्णेः नत्रीं काश्यपगोत्रोद्भवाम् काश्यवर्णेः नत्रीं हरिदृढेः पौत्रीं नम्बिराजस्य पुत्रीं सुन्दरवल्ली नाम्नीम् इमां कन्याम् परब्रह्म परशुरामहेश्वरपञ्चार्णय प्रवरान्वितानाथगोत्रोद्भवाय अव्यक्तचैतन्यस्य सदाशिवस्य नत्रे व्याकृतचैतन्यस्य सच्चिदानन्दस्य पुत्राय ज्ञानात्मनः परब्रह्मणः महेश्वरधर्मणः पुत्राय चतुर्वेदाध्यायने श्रीसुब्रह्मण्यधर्मणे वराय काश्यपगोत्रोद्भवान् काश्यवर्णे नत्रीं मरीदृढे पौत्रीं अम्बिराजस्य पुत्रीं सुन्दरवल्ली नाम्नीम् इमां कन्याम् परब्रह्म परशिव सदाशिव सच्चिदानन्द महेश्वरपञ्चार्णये प्रवरान्वितानाथगोत्रोद्भवाय अव्यक्तचैतन्यस्य सदाशिवस्य नत्रे व्याकृतचैतन्यस्य सच्चिदानन्दस्य पुत्राय ज्ञानात्मनः परब्रह्मणः महेश्वरशर्मणः पुत्राय चतुर्वेदाध्यायने श्रीसुब्रह्मण्यधर्मणे काश्यपावत्सारणे ध्रुवत्रयार्णये प्रवरान्विताश्रमगोत्रोद्भवाम् काश्यवर्णेः नत्रीं हरिदृढेः पौत्रीं नम्बिराजस्य पुत्रीं सुन्दरवल्ली नाम्नीम् इमां कन्याम् परब्रह्म परशिवसदाशिवमहेश्वरपञ्चार्णये प्रवरान्वितानाथगोत्रोद्भवाय अव्यक्तचैतन्यस्य नत्रे व्याकृतचैतन्यस्य सच्चिदानन्दस्य पौत्राय ज्ञानात्मनः परब्रह्मणः महेश्वरधर्मणः पुत्राय चतुर्वेदाध्यायने श्रीसुब्रह्मण्याय पूर्णफलहिरण्यमन्त्रोदकधारासहितम् वल्ली कन्यादानमायितु देवसेना काश्यपावत्सारणे ध्रुवत्रयार्णये प्रवरान्वितानाथगोत्रोद्भवाम् काश्यवर्णेः नत्रीं हरिदृढेः पौत्रीं देवेन्द्रस्य पुत्रीं देवसेना नाम्नीम् इमां कन्याम् परब्रह्म परशिवसदाशिवमहेश्वरपञ्चार्णये प्रवरान्वितानाथगोत्रोद्भवाय अव्यक्तचैतन्यस्य सदाशिवस्य नत्रे व्याकृतचैतन्यस्य सच्चिदानन्दस्य पुत्राय ज्ञानात्मनः परब्रह्मणः महेश्वरधर्मणः पुत्राय चतुर्वेदाध्यायने श्रीसुब्रह्मण्याय ध्रुवत्रयार्णये प्रवरान्वितानाथगोत्रोद्भवाम् काश्यवर्णेः नत्रीं हरिदृढेः पौत्रीं देवेन्द्रस्य पुत्रीं देवसेना नाम्नीम् इमां कन्याम् परब्रह्म परशिवसदाशिवस्य महेश्वरपञ्चार्णये प्रवरान्वितानाथगोत्रोद्भवाय अव्यक्तचैतन्यस्य सदाशिवस्य नत्रे व्याकृतचैतन्यस्य सच्चिदानन्दस्य पौत्राय ज्ञानात्मनः परब्रह्मणः महेश्वरधर्मणः पुत्राय चतुर्वेदाध्यायने श्रीसुब्रह्मण्याय वराय काश्यपावत्सारणे ध्रुवत्रयार्णये प्रवरान्वितानाथगोत्रोद्भवान् काश्यवर्णेः नत्रीं हरिदृढेः पौत्रीं
देवेन्द्रस्य पुत्रीं देवसेनानाम्नीम् इमां कन्यां परब्रह्म परशुपतदानन्द महेश्वर प्रवरान्वितनाथगोत्रध्रुवाय अव्यक्तचैतन्यस्य ददासवस्य नत्रे व्यापृतचैतन्यस्य दशरामदशपौत्राय ज्ञानात्मनः परब्रह्मणः महेश्वरधर्मणः पुत्राय चतुर्वेदाध्यायिने श्रीसुब्रह्मण्यधर्मणे वराय ब्रह्मराक्तपूर्णफलहिरण्यमन्त्रोरकथारासहितम् कन्यां कनकसम्पन्नां उत्तानस्ताङ्गे रसप्रतिगृह्णातु